धारेरुत्तमरणः इति सूत्रस्य उदाहरणं विद्यते। भक्ताय धारयति मोक्षम हरिः। हरिः भक्ताय मोक्षम धारयति। अत्र उत्तमरणः कः अस्ति? भक्तः। अधमरणः कः अस्ति? हरिः। तो हरिः कथं हरौ कथम अधमरणत्वं भवितुमर्हति? भक्ते च कथम उत्तमरणत्वं भवितुमर्हति? तत्र कारणमिदमस्ति यद् पत्रं पुष्पं फलं तोयं येन केनापि माध्यमेन यदा भक्तः हरिं समर्पयति, हरिः भक्तेन समर्पितं यद्द्रव्यं तद्द्रव्यं ऋणं मत्वा निश्चिते काले मोक्ष रूपेण तम परिवर्तयति। अतः हरि क्या हुए? हरि हो गए अधमरण और भक्त हुआ उत्तमरण। भक्त के द्वारा पत्र पुष्प फल जिस किसी रूप में जो कोई वस्तु हरि को समर्पित हुई, हरि ईश्वर उस भक्त का उस पत्र समर्पित पत्र पुष्प फल को जल को ऋण मान करके एक निश्चित समय में उसको मोक्ष के रूप में परिवर्तित कर देते हैं, वापस कर देते हैं, यानी उसको मोक्ष दे देते हैं। अतः ये यहाँ भक्त की भक्ताय धारयति मोक्षम हरिः, अतः भक्त की यहाँ संप्रदान संज्ञा होती है। तो हरिः भक्ताय मोक्षं धारयति इत्यत्र कर्तृत्वेन विवक्षितं पदं विद्यते हरिः इति। तत्र हरौ कथम अधमरणत्वं भक्ते च कथम उत्तमरणत्वम् इति विचारणायाम् इदमेव आगच्छति यत् यथा लोके यः जनः धनं गृह्णाति सः अधमरणः भवति, यस्मात् जनात् धनं गृह्णाति सः उत्तमरणः भवति। प्रकृते पत्रं पुष्पं फलं तोयं येन केनापि माध्यमेन यः भक्तः येन रूपेण हरिं समर्पयति, हरिः भक्तेन समर्पितं वस्तु ऋणं मत्वा मोक्ष रूपेण नियत काले तम प्रत्यर्पयति। अतः भक्तः उत्तमरणः हरिश्च अधमरणः। तो यह अधमरणः तस्य कर्तृसंज्ञा, यश्च उत्तमरणः तस्य संप्रदान संज्ञा। अतो अत्र हरिः भक्ताय मोक्षं धारयति इत्यत्र भक्तः उत्तमरणः उत्तमरणत्वेन विवक्षितस्य भक्तस्य संप्रदान संज्ञा सति संप्रदान संज्ञा सत्यां संप्रदान संज्ञायाम् अत्र चतुर्थी विभक्तिः एतावता भक्ताय धारयति मोक्षम हरिः। अब उत्तमरणः इति किम्? अर्थात धारि धातु समभिव्याहारे धारि धातु निष्पन्न क्रियावाचक पद घटित वाक्य प्रयोगे उत्तमरणत्वेन विवक्षितस्यैव संप्रदान संज्ञा भवति। नान्यस्य संप्रदान संज्ञा मा भूत् अन्यस्य संप्रदान संज्ञा मा भूत्। एतदर्थम् उत्तमरणं धारेरुत्तमरणः इति सूत्रे उत्तमरणः इति पदस्य पाठः कृतः। यदि उत्तमरणस्य इति पदस्य पाठः न स्यात् तदा सूत्रस्य स्वरूपं किं भविष्यति? सूत्रस्य स्वरूपं धारेः इदमेव भविष्यति। तो अस्मिन् सूत्रस्वरूपे सूत्रार्थः अयमेव संपद्यते यद् धार्यः धातुः तेन धातुना निष्पन्ना या क्रिया तेन धातुना निष्पन्नं यत् क्रियावाचकं पदं तद पद घटित वाक्य प्रयोगे संप्रदान संज्ञा भवति। उत्तमरणत्वेन विवक्षितः स्यात् अधमरणत्वेन विवक्षितो वा स्यात् तत्र उत्तमरणत्व अधमरणत्वयोः कश्चन नियमः न भविष्यति। एतावता
भक्ताय धारय एतावता देवदत्ताय शतं धारयति ग्रामे इत्यत्र यथा उत्तमर्णत्वेन विवक्षितस्य देवदत्तस्य संप्रदान संज्ञा तथैव ग्रामस्यापि कर्म संप्रदान संज्ञायाः आपत्तिः स्यात् तन्माभूत् एतदर्थं सूत्रे उत्तमर्णः इति पदस्य पाठः कृतः वर्तते। यदा सूत्रे उत्तमर्णः इति पदस्य प्रयोगः क्रियते, पदस्य पाठः क्रियते, तदा उत्तमर्णत्वेन विवक्षितं यत् प्रातिपदिकम् उत्तमर्णत्वेन विवक्षितं यद् भवति तस्यैव संप्रदान संज्ञा, अन्यस्य संप्रदान संज्ञा न भवति। तो देवदत्तः शतं धारयति ग्रामे इत्यत्र उत्तमर्णत्वेन विवक्षितं देवदत्तः देवदत्तः इति पदं देवदत्त इति पदम्, अतः देवदत्तस्यैव संप्रदान संज्ञा। यस्मिन् स्थाने सः देवदत्तः शतं गृह्णाति, शतरूप्यकाणि गृह्णाति, तदस्थानं तु न उत्तमर्णः, तदस्थानं तु न अधमर्णः। अतः उत्तम अधमर्णत्वेन विवक्षितं या उत्तमर्णत्वेन विवक्षितस्य भिन्नस्य ग्रामस्य संप्रदान संज्ञा व्यावृत्त्यर्थं सूत्रे उत्तमर्ण ग्रहणं कृतम्। अतः देवदत्ताय शतं धारयति ग्रामे इत्यत्र ग्रामे इत्यस्य संप्रदान संज्ञा न भवति। तृतीयं सूत्रं विद्यते स्पृहेः रीप्सितः। अस्मिन् सूत्रेपि द्वे पदे स्तः। स्पृहेः इत्येकं पदम्, ईप्सितः इति द्वितीयं पदम्। स्पृह धातु इच्छायां वर्तते। धातु पाठे चुरादिगणे स्पृह इच्छायां, नहीं स्पृह ईप्सायां। तो ईप्सा किं भवति? इच्छा एव। तर्हि स्पृह धातु इच्छा ईप्सा रूपे अर्थते विद्यते। एकश्च नियमः यद् इकस्तिपौ धातु निर्देशः। यदा कस्यचित् धातु विशेषस्य बोधयितुम् इच्छति भवान् तदा तद्धातुना स्तिप् प्रत्ययः कर्तव्यः अथवा इक प्रत्ययः कर्तव्यः। यथा भवतेरः, तो भवतेरः इत्यत्र कः धातुः विवक्षितः भवति? भू धातुरेव विवक्षितः भवति। तो यदा कस्यचित् एकस्यैव धातोः एक ग्रहणस्य विवक्षा वर्तते तदा तद्धातुना स्तिप प्रत्ययः अथवा इक प्रत्ययः कर्तव्यः। स्पृहेः इत्यत्रापि स्पृहेः इति पदं षष्ठ्याः एकवचनं। तो स्पृह इति प्रातिपदिकं वर्तते। स्पृह इति प्रातिपदिकं कथं निष्पद्यते? तो स्पृह धातुना इकस्तिपौ इति वार्तिकेन इक प्रत्ययः, इक प्रत्यय कृते सति स्पृह इति भवति। स्पृह रूपस्य प्रातिपदिकस्य षष्ठ्यैक वचने स्पृहेः इति भवति। अतः स्पृह पदेन स्पृहेः पदेन किं ग्रहणं? स्पृहेः या स्पृहा इति पदेन कस्य ग्रहणं कर्तव्यं? तदा ईप्सार्थक धातोरेव। द्वितीयं पदम् अस्ति ईप्सितः। ईप्सितः आप धातोः यदा सन प्रत्ययः भवति तदा आप सा इति दशायाम् आप ज्ञाप धाम ईत आप ज्ञाप धाम ईत इत्यनेन सूत्रेण ईत्वे कृते ईप्स इति भवति। ईप्स इत्यस्मात् धातोः अक्ता प्रत्ययः, कर्मणि अक्ता प्रत्ययः। अतः ईप्सता अक्ता प्रत्ययस्य आर्धधातुकत्वेन आर्धधातुकस्य बलादेः इत्यनेन सूत्रेण इडागमः ईप्स ईता इकार परतः आतो लोपी टिचा इत्यनेन सूत्रेण सकारोत्तरवर्ती अकारस्य लोपे कृते सति ईप्सित इति भवति। प्रथमैक वचने ईप्सितः। अत्र विवेचनीयम्, अत्र ध्यानं दातव्यं। यत्
पूर्वम आप धातु, तदनंतरम इच्छार्थक सन प्रत्यय, तदनंतरम अक्ता प्रत्यय। बारंबारं मया कथितमेव यद सविषयक धातु समभिव्याहारे कर्मणि प्रत्ययानां विषयतार्थः। अतः अक्ता प्रत्ययस्य अत्र अर्थः अस्ति विषयता। सा च विषयता उद्देश्यता रूपा, यतो हि विषयता नानाविधा भवति। नानाविधासु विषयतासु अत्र उद्देश्यताख्या विषयता या उद्देश्यता रूपा विषयता गृह्यते। भवतु नाम अक्ता प्रत्ययस्य अर्थः जाता उद्देश्यता रूपा विषयता। अक्ता प्रत्ययस्य प्रकृतिर् किमस्ति? तो अक्ता प्रत्ययस्य प्रकृतिरस्ति ईप्स इति। ईप्स इत्यस्मिन् तो अक्ता प्रत्ययस्य प्रकृति या प्रकृतिः, अक्ता प्रत्ययस्य या प्रकृतिः, तस्यां प्रकृतौ अपि अंशद्वयं विद्यते। एकः अंशः आप, द्वितीयः अंशः सन इति, सा इति। आप धातोः संबंधः अर्थः, सन प्रत्ययस्य इच्छा अर्थः, इच्छार्थे सन अत्र जातः। अतः सच संबंधः आप धातोः यः संबंधः अर्थः, सच संबंधः फलाश्रयत्व रूपः। और सन प्रत्ययस्य अर्थः अस्ति इच्छा, अक्ता प्रत्ययस्य अर्थः अस्ति विषयता। तर्हि एवं सति सम्मिल्य अर्थः किं भविष्यति? फलाश्रयत्व प्रकारिका इच्छा, इच्छा उद्देश्यम। ईप्सित इति पदस्य अर्थः जातः फलाश्रयत्व प्रकारिका इच्छोद्देश्यम, फलाश्रयत्व प्रकारिका या इच्छा तदुद्देश्यम इति ईप्सित पदस्य अर्थः। तो फलाश्रयत्व प्रकारिका या इच्छा तद उद्देश्यः। एवं रीत्या स्पृहेरीप्सितः सम्मिल्य अर्थः, स्पृहेरीप्सितः इति सूत्रस्य सम्मिल्य कः अर्थः जातः? तो स्पृहत इच्छा एवंच फलाश्रयत्व प्रकारिका या इच्छा तद उद्देश्यम यद भवति तस्यैव संप्रदान संज्ञा। यथा पुष्पेभ्यः स्पृहयति। तो देवदत्तः पुष्पेभ्यः स्पृहयति इत्यस्य किम् इति वाक्यस्य कः अर्थः? यत् देवदत्तस्य पुष्प संबंधनी इच्छा वर्तते। तो देवदत्तस्य पुष्प संबंधनी इच्छा वर्तते इत्यत्र पुष्पपदस्य संप्रदान संज्ञा भवति। कथमिति चेत् श्रूयताम्। तो देवदत्तः पुष्पेभ्यः स्पृहेति, फलाश्रयत्व प्रकारक इच्छा उद्देश्यः एव ईप्सित पदार्थः। तो फलाश्रयत्व प्रकारक अत्र फलम अस्ति इच्छा, तादृश तस्याः इच्छायाः विषयता संबंधेन आश्रयः वर्तते पुष्प इति। अतः फलाश्रयत्व प्रकारक इच्छोद्देश्यतायाः विषयः कः वर्तते? पुष्प। अतः पुष्प पदार्थस्य पुष्प पदस्य संप्रदान संज्ञा सत्यां संप्रदान संज्ञायाम् अत्र चतुर्थी विभक्ति जाता। तो पुष्पेभ्यः स्पृहयति। यदा अत्र संप्रदानत्वेन विवक्षा न कृता वर्तते किंतु कर्मत्वेन विवक्ष्यते चेत् तदा अत्र कर्म संज्ञा अपि भविष्यति। कर्म संज्ञाम् आदाय द्वितीया विभक्तिरपि भवितुमर्हति। अतः पुष्पाणि स्पृहयति अयमपि इदमपि वाक्य प्रयोगः जायते एव। इदमपि वाक्य प्रयोगः साधुरेव। एवंच पुष्पेभ्यः स्पृहेरीप्सितः अतएव उक्तम स्पृहतेः प्रयोगे इष्टः संप्रदानं स्यात्। स्पृह धातु समभिव्याहारे इष्टः फलाश्रयत्व प्रकारक इच्छोद्देश्यस्य संप्रदान संज्ञा भवति। पुष्पेभ्यः स्पृहेति। यदि अस्मिन् सूत्रे ईप्सितः इति पदस्य ग्रहणं न स्यात् तदा स्पृहेः इदमेव सूत्रस्वरूपं स्यात्। अस्मिन् सूत्रस्वरूपे स्पृह धातु समभिव्याहारे यस्य कस्यापि संप्रदान संज्ञायां संजातायां पुष्पेभ्यः बने स्पृहेति इत्यत्र स्पृह यद्यपि इच्छा विषयः पुष्प इति वर्तते
किंतु यदि विषयताश्रय बोधकस्य पदस्य विषयताश्रय बोधकं पदम न स्यात् तदा वने इत्यस्यापि वन पद वन रूप प्रातिपदिकस्यापि संप्रदान संज्ञा स्यात् तत्रापि चतुर्थी स्यात् तन्माभूत एतदर्थं सूत्रे ईप्सितः इति ग्रहणं कृतं। यदा सूत्रे ईप्सितम् इति ग्रहणं क्रियते तदा इच्छोद्देश्य विषयताश्रयस्य फलाश्रयत्व प्रकारक इच्छोद्देश्य विषयताश्रयस्यैव कर्म संप्रदान संज्ञा भविष्यति न तु सामान्यस्य। अतः पुष्पेभ्यः वने स्पृहेति। यथा मया उक्तं यत् कर्तुरीप्सिततमं कर्म इति सूत्रे ईप्सिततमं ग्रहणं कृतं वर्तते। अस्मिन् सूत्रे ईप्सित इति पदं ग्रहणं कृतं वर्तते। वारणार्थानाम् ईप्सितः इत्यस्मिन् सूत्रे ईप्सित ग्रहणं कृतं वर्तते। तत्र ईप्सित ईप्सिततमं तम प्रत्ययस्य या प्रकृतिः सा प्रकृतित्वेन तद प्रकृतित्वेनैव विवक्षितं वर्तते ईप्सित इति। तो ईप्सित मात्रे कर्म संज्ञा ईप्सित तम मात्रे कर्म संज्ञा भवति ईप्सित मात्रे संप्रदान संज्ञा भवति। तदेव उक्तं यदि ईप्सित मात्रे इयं संज्ञा प्रकर्ष विवक्षायां तु ईप्सित मात्रे इयं संज्ञा अर्थात फलाश्रयत्व प्रकारक इच्छा उद्देश्य मात्रे इयं संज्ञा भवति। फलाश्रयत्व प्रकारक इच्छोद्देश्य मात्रे इयं संज्ञा भवति। यदा प्रकर्षः विवक्षते अर्थात ईप्सित तम इति विवक्षते तदा कर्तुरीप्सिततमं कर्म इत्यनेन सूत्रेण कर्म संज्ञैव जायते। तदानीन्तन काले पुष्पाणि स्पृहयति अयमेव प्रयोगः भवति। अतः पुष्पेभ्यः स्पृहयति पुष्पाणि स्पृहयति इति उभयमपि साधु। तृतीयं सूत्रं विद्यते या अग्रिमं सूत्रं विद्यते कुरु द्रुहेषु यार्थानां यं प्रति कोपः। अत्रापि क्रुध द्रुह असूया ईर्ष्या एतदनन्तरम् अर्थशब्दस्य उपादानं कृतं वर्तते। एवञ्च क्रुध्यर्थकाः द्रुहार्थकाः असूयार्थकाः ईर्ष्यार्थकाश्च ये धातवः तेषां धातूनां प्रयोगे यं प्रतिकोपः अर्थात यम प्रति कोपः क्रोधः यद विषयकः कोपः तस्यैव संप्रदान संज्ञा भवति। तो यम प्रति कोपः कस्य क्रोध द्रुह असूया ईर्ष्या। तत्र क्रोधः किं भवति तो क्रोध द्रुह क्रोधः द्रोहः क्रुध धातुः सकर्मकः द्रुह धातुः अपि सकर्मकः। अतः अत्र धातुद्वयस्य सकर्मकत्वेन कर्म संज्ञा प्राप्ता तां कर्म संज्ञां प्रबाध्य संप्रदान संज्ञा भवति। क्रुद्धः असूया अर्थात निंदा स्वयमेव मूलकारः कथयिष्यति स्वयमेव मूलकारः प्रतिपादनं करिष्यति। यदि कः अस्ति कोपः कः अस्ति द्रोहः कः अस्ति असूया अथ च का अस्ति ईर्ष्या। अतः अहं न कथयामि इदानीं। तो एतेषां एतदर्थक ए धातवः तेषां धातूनां प्रयोगे यं प्रति कोपः कोप विषयीभूतः यः तस्य संप्रदान संज्ञा भवति। यथा अतएव वृत्तौ लिखितं वर्तते क्रुद्दुह्यादियार्थानां प्रयोगे यं प्रतिकोपः सः उक्त संज्ञा स्यात् अर्थात संप्रदान संज्ञा स्यात्। यथा हरये क्रुध्यति देवदत्तः हरये क्रुध्यति क्रुध धातोः क्रोधानुकूलो व्यापारः। तो क्रोधानुकूलो व्यापारः विद्यते देवदत्ते तद् व्यापारजन्यं यत् फलं क्रुध इति तद क्रोधः किं विषयकः तद् हरि विषयकः। अतः हरि विषयकस्य कोपस्य सत्वात् यं विषयकः कोपः
यम प्रतिकोपः यम विषयकः कोपः तद कोपाश्रयस्य तद कोप विषयभूतस्य कोप विषयीभूतस्य हरेः संप्रदान संज्ञा हरे क्रुध्यति दुह्यति ईर्ष्यति अथ च असूयति। क्रोधस्य कारणं किं? किन्तु कोप प्रभवाः एव क्रोधाः। कोप क्रोध इत्यनयोर्मध्ये अस्ति कश्चन भेदः। तं भेदमपि अग्रे प्रतिपादनं तस्य भेदस्यापि अग्रे प्रतिपादनं भविष्यति। इदानीं यं प्रतिकोपः किं? कोप विषयीभूतः यः तस्यैव संप्रदान संज्ञा। यः कोप विषयीभूतः नास्ति तस्य संप्रदान संज्ञा न भवति। यथा भार्याम् ईर्ष्यति, अत्र ईर्ष्या विषयीभूतः। ईर्ष्यायाः कारणं देवदत्तः भार्याम् ईर्ष्यति इत्यस्मिन् वाक्ये ईर्ष्यायाः कारणं भार्या नास्ति, ईर्ष्यायाः कारणमस्ति देवदत्तस्य भार्यां यः कश्चन अन्यः पश्यति। अन्येन पश्यति, अतः यः पश्यति सः क्रोध विषयीभूतः, सः क्रोध विषयः, न तु भार्या क्रोध विषयः। तत्र भार्यायाः कः दोषः? यः जनः तां पश्यति इति। अतः अन्यं प्रतिकोपः विद्यते, भार्यां प्रतिकोपः न विद्यते। अतः यं प्रतिकोपः दर्शकं प्रति तस्यैव संप्रदान संज्ञा भवितुमर्हति, भार्यायाः संप्रदान संज्ञा न भवितुमर्हति। अतः भार्या ईर्ष्यति इति। तदेव अग्रे लिखितं मा एनम् अन्यो अद्राक्षीत् इति। एनं भार्याम् अन्यं मा अद्राक्षीत्, एनं भार्याम् अन्यं मा अद्राक्षीत्, अपरः जनः मां पश्यतु इमां भार्याम् इति अस्य वाक्यस्य तात्पर्यं विद्यते। इदानीं कः अस्ति क्रोधः, कश्च अस्ति द्रोहः, असूया च का अस्ति, ईर्ष्या च का अस्ति, अनयोः एतेषां चतुर्णां मध्ये को भेदः इति प्रतिपादयितुम् आह ग्रंथकारः क्रोधो अमरसः। क्रोधः अमरसः अर्थात अमरसः। अमरसः इत्यस्य किं तात्पर्यम्? अर्थात मुख के द्वारा जो लालिमा या भंगिमाओं के द्वारा जो प्रकट होता है उसी को, उसका वही कोप का व्यंजक है, उसी को कहते हैं अमरस। क्रोधो अमरसः। द्रोह किमस्ति? अपकारः। लोक में ऐसा देखा जाता है कि किसी वस्तु को नष्ट कर देने से